श्रीमद् वाल्मीकि रामायणं आरण्यकाण्डं विंशः सर्गः। शूर्पणखया समानीतान् राक्षसान् विलोकयन् रामः सीतारक्षणे लक्ष्मणं नियोज्य सज्जीकृतधनुः स्वनामकुले संश्राव्य चिच्छिषीविषा निवर्तध्वमित् अब्रवीत् तदनादृत्य युध्यमानांश्च जगान। शूर्पणखा करान्तिकमेत्य राक्षसवधं शशंस। ततः शूर्पणखा घोरा राघवाश्रममागता राक्षसा नाचक्षे तौ भ्रातरौ सह सीतया ते रामं पर्णशालायामुपविष्टं महाबलं ददृशु सीतया सार्धं लक्ष्मणेनापि सेवितं। तां दृष्ट्वा राघव श्रीमान् आगतांस्तांश राक्षसान् अब्रवीत् भ्रातरं रामो लक्ष्मणं दीप्त तेजसं। मुहूर्तं भव सौमित्रे सीतायाः प्रत्यनन्तरः इमानस्यावदिष्यामि पदवीमागतामनिह। वाक्यमेतत्ततः श्रुत्वा रामस्य विदितात्मनः तथेति लक्ष्मणो वाक्यं राघवस्य प्रपूजयन्। राघवोऽपि महच्छापं चापीकरविभूषितं चकार सज्जं धर्मात्मा तानि रक्षांसि चाब्रवीत्। पुत्रौ दशरथस्यावां भ्रातरौ रामलक्ष्मणौ प्रविष्टौ सीतया सार्धं दुश्चरं दण्डकावनं फलमूलाशनौ दान्तौ तापसौ ब्रह्मचारिणौ वसन्तौ दण्डकारण्ये किमर्थम् उपहिंसत। युष्मान् पापात्मकान् महात्मकान् हन्तुं विप्रकारान्यमिहिवे ऋषीणां तु नियोगेन सम्प्राप्तः स शरासनः। तिष्ठतैवात्र सन्तुष्टा नोपावर्तितुमर्हत यदि प्राणैरिहार्थो वा प्राणैरिहार्थो वो विनर्थध्वं निशाचराः। तस्य तद्भव वचनं श्रुत्वा राक्षसास्ते चतुर्दश ऊचुर्वाचं सुसंकृत्ता ब्रह्मज्ञाशूलपानयः। संरक्तनयना घोरा रामं संरक्तलोचनं परुषा मधुराभाषं दृष्टा दृष्टपराक्रमं। क्रोधमुत्पाद्य नो भर्तुः स्वरकरस्य सुमहात्मनः। त्वमेव हास्यते प्राणान् सद्योऽस्माभिर्हता युधि काहिते शक्तिरेकस्य बहूनां रणमूर्धनि। अस्माकम् अग्रतस्थातुं किं पुनर्योद्धुमाहवे येभिर्बाहु प्रयतुक्तैश्च परिगैः शूलपट्टिशैः। प्राणान् त्यक्ष्यामि वीर्यं च धनुश्च करपीडितम् इत्येवमुक्त्वा संरद्धा राक्षसास्ते चतुर्दश उद्यतायुधनिसृंशा राममेवाभिदुद्रुवुः। चिक्षुपुस्तानि शूलानि राघवं प्रति दुर्जयं तानि शूलानि काकुस्तः समस्तानि चतुर्दश। तावाद्भिरेव निच्छिच्छेद शरैः काञ्चन भूषितैः। ततः पश्यन्महातेजा नाराचान् सूर्यसन्निभान्। जग्राह परमक्रुद्धश्चतुर्दश शिलाशितान् गृहीत्वा धनुरायम्य लक्ष्मणानुद्दिश्य राक्षसान्। मुमोच राघवो बाणान् वज्रानिव शतक्रतुः रुक्मपुङ्गाश्च
विशिका दीप्ता हेम विभूषिताः ते भित्वा रक्षसां वेगात् वक्षांसि रुधिरत्लुताः विनिष्पेतुस्तथा भूमौ वल्मीकादिव पन्नगाः तैभग्न हृदया भूमौ भिन्नमूला इव द्रुमाः निपेतु शोणितस्नाता विकृता विगता सवः तान् भूमौ पतितान् दृष्ट्वा राक्षसी क्रोधमूर्छिता परित्रस्ता पुनस्तत्र व्यसृजत् भैरवस्वनान् सानदन्ति पुनर्नादं जवाच्छूर्पनखा पुनः उपगम्य खरं सातु किञ्चित् संशुष्कशोणिता पपात पुनरेवार्ता सनिर्यासेव वल्लरी भ्रातुः समीपे शोकार्ता ससर्जनिनदं महत् सस्वरं मुमुचे बाष्पं विवर्णवदना तदा निपातितान् प्रेक्ष्य रणे तु राक्षसान् प्रदाविता शूर्पणखा पुनस्ततः वदं च तेषां निखिलेन राक्षसां शशंस सर्वं भगिनी खरस्य सा इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे विंशतितमः सर्गः।